ॐ विश्वं शान्तिमतो कामकानमत्र श्रीमान् श्रीनवदिविश्रमाहं तस्य स्वपरिवार स्वकुटुम्ब च धवसपिते सर्वग्रह सर्वपीडा सर्वव्याधि क्षयकारकं सर्वरिष्ट खण्डनिदार्थम् आयुर्यर्थं ग्रहव्यर्थं सर्वरोग सर्वपीडामर्चनिदार्थं सर्वपीडा ध्वंसनिदार्थं सर्वग्रह समुद्रपूजानिदार्थं शिवं भवतु सन्ततावाहनमन्त्रस्य ब्रह्मा विष्णु महेश्वर देवता मामलामासमवर्ग ब्राह्मणाय नमः श्रीरावाहं जयदेवं दक्षिण कल्मामलामासमृतमा घटसमा इति गजवान् झुमकेश्वरी अग्रह शान्तिता सर्वदेवता मुञ्जदेवता कुलदेवता शिव अष्ट शिव सहस्रनामाय नमः। 33 कोटि शिवाय नमः। 33 शिवलिंगाय नमः। 33 ब्राह्मणाय नमः। 33 ब्रह्मदेवताय नमः। 33 कोटि देवी देवाय नमः। 33 कोटि गोमाताय नमः। 33 कोटि सर्वदेवादेव्यावाहनं सर्व वैद्यानुष काशी विश्वनाथ ज्योतिर्लिंगाय नमः। पुरी जगन्नाथ महापुरुदेवताभ्यो नमः। तस्य सूर्यदेवता चंद्रदेवताय नमः। नवग्रह दक्ष सावित्री देवताय नमः। सर्वदेवादेवाहं सुमन्तु सुमन्तु शान्तिर्भवतु। स्वस्ति न इन्द्रः वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति न बृहस्पतिर्दधातु। ॐ अपवित्रपवित्रेभ्यः सर्ववस्तुगतो विवा यः सम्मन्यः स्मरे पुण्डरीकाक्षो शोभान्तरः शुचि। ॐ चन्दनस्य महापुण्यं पवित्र पापनाशन हरते ॐ चन्दनस्य महापुण्यं पवित्र पापनाशन आपदे हरते नित्यं लक्ष्मी तिष्ठति सर्वदा। ॐ चन्दनाय नमः। चन्दनाय मावाहामि अत्रागच्छत। ॐ नमः शिवाय महादेवाय नमस्तुते। चन्दनाय समर्पयामि गन्धद्वाराधरादिश्चं निश्य पुष्य करिष्यणे ईश्वरी सर्वभूतानां तामप्रेति गन्धं गन्धाय नमः। गन्ध चन्दनाय नमः। ॐ नमः शिवाय महादेवाय नमस्तुते। नमो भवलिंगवताराय नमः। ॐ नमः वृषभाय नमः। बटुकब्राह्मणाय नमः। मधुवार्ताय मधुघ्रं तस्नव मधुमा दुर्गा भण्डो मधु मधु मधु। ॐ नमः मधु मधु देवो शान्ति शान्ति शान्तिदेव नुवासनं नमः। मधुवार्ताय ते मधुघ्रं तस्नव मधुमा दुर्गा भण्डो अभिषेकाय नमः। शिवमस्तके मधुदानाय नमः। ॐ तस्य तस्य सर्व इत्राय नमः। चिन्ताय नमः नमः। ॐ गङ्गेश्य यमुनैश्चैव गोदावरी गङ्गा शक्तिमाताय नमः। वैतरणी माता गंगा यमुना सती माता गंगेश यमुनेश्चैव गोदावरी सरस्वती वन्दे सिन्धुकामि। ॐ घृताय समर्पयामि। ॐ घृताय समर्पयामि। घृताय समर्पयामि। नमो भगवते रुद्राय नमः। शिवं करोति कल्याणं शिवं करोति कल्याणं। नमः सुहासनं नमः पादासनाग्नि स्वाहा। ॐ श्री महाश्री श्री मान्य महागणाधिपतये नमः। ॐ लक्ष्मीनारायणाभ्ये नमः। ॐ उमा उमा ॐ उमा महेश्वराभ्ये नमः। ॐ वाणीहिरण्यगर्भाय नमः। ॐ सचि पुरन्दरभ्ये नमः। ॐ मातृपितृकमलचरणभ्ये नमः। ॐ इष्टदेवताभ्ये नमः। ॐ कुलदेवताय नमः। ॐ ग्रामदेवताय नमः। ॐ वास्तुदेवताय नमः। ॐ स्थानदेवताभ्ये नमः। ॐ सर्वपितृभ्ये नमः। ॐ सर्वपे ब्राह्मणाय नमः। ॐ श्री सिद्धिबुद्धे सहिताय श्री महागणाधिपतये नमः। नमः। ॐ सर्वारिष्ट निवारणं स्त्रोतं स्त्रोतं। ॐ गं गणपतये नमः। सर्वविघ्नविनाशाय सर्वहं गं गणपतये नमः। सर्वविघ्नविनाशाय सर्वरिष्ट निवारणाय सर्वशुभप्रदाय बालानं बुद्धिप्रदाय नानाप्रकार भूमिप्रदाय मनोवञ्चितफलरक्षां कुरु कुरु स्वाहा। ॐ गुरुवे नमः। श्रीकृष्णाय नमः। बलभद्राय नमः। श्रीरामाय नमः। ॐ हनुमन्ते नमः। शिवाय नमः। जगन्नाथाय नमः। ॐ बद्रीनारायणाय नमः। श्रीदुर्गादेव्यै नमः। ॐ सूर्याय नमः। चन्द्राय नमः, भौमाय नमः, बुधाय नमः, रव्ये नमः, ॐ भृगव्ये नमः, शनिश्चराय नमः, ॐ रामवे नमः, कुचनकाय नमः, नमः गुरु गुरु नमः, अमनवर हरिहृदाय एवं दृश्यश्रुत येषु हृदयस्थं तं तैः विवच्यते नो दिवि एनो नान्यो कस्मिन् हर्ति नाथ भवन्तर्पि। ॐ नमः मणिभद्रे जय विजय पराजिते भद्रे लभ्यं कुरु कुरु स्वाहा। ॐ भूर्भुवस्व तत्सवितवर्णं भार्गदेवस्य धीमहि धियो यो न प्रचोदयात् सर्वविघ्न सन्धि कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीवटुकभैरवाय माञ्जामस्वरूपाय दीर्घारिष्टविनाशाय नानाप्रकार भोगप्रदाय सर्वारिष्ट हर हर पच पच हर हर कच कच राजद्वारे जय कुरु कुरु विवाह लाभं वृद्धि बुद्धि रणे शत्रुण विनाशाय विनाशाय पूर्णाय कुरु कुरु स्त्री व्याप्ति कुरु कुरु हुं फट् स्वाहा। ॐ नमो भगवते वासुदेवाय नमः, नमो भगवते विश्वमूर्ति नारायणाय श्री पुरुषोत्तम रक्षं रक्षं नित्यं प्रत्यक्षं परोक्षं वा आदिनं पच पच विश्वमूर्ति गान हन हन एकानिकं द्वानिकं त्रयानिकं चतुर्निकं जरो नाश नाश चतुरग्निबाधनं अष्टाधिक्षानं रोगानुष्टान हन हन सर्वदोषभञ्ज भञ्ज तद सर्वनाश नाश स स स आकर्ष आकर्ष शत्रु मार मार उच्चार उच्चार विद्वेष विद्वेष स्तंभ स्तंभ निर्वाण विघ्न हन हन दह दह पच पच मथ मथ विद्विंस विद्विंस विद्रावय विद्रावय चक्रगृहीतं शीघ्रमापि चक्रेण हर हर पाविद्यं छेद छेद चौरासी चटकान् विस्फोट नाश नाश वाच सुख दृष्टि सर्पसिंह बाघ अधिपत चतुर परिब्रह्मातर विभन्तर्मे अन्यान्य व्यापिकयुतं देशकालं स्नानं सर्वान् हन हन विद्युमेघनदि पर्वत अष्टव्याधि सर्वस्थानानि व्याप्तिं विनोचोरान् सर्वपद्रवनाशनाय प्रसन्नं विदार विदार परचक्र निवारणाय दह दह रक्षां कुरु कुरु रक्षां कुरु कुरु। ॐ नमः भगवते ॐ नमो नारायण हुं फट् स्वाहा ठ ठ ह्रीं ह्रीं ॐ ह्रीं क्लीं भुवनेश्वराय नमः नमः। हरि ओं शिष्टदेव्ये नमः टङ्किनी शङ्किनी देव्ये महापीठासिनी ॐ ऐं चक्रिणं अहं रक्षां कुरु कुरु सर्वव्याधिहरणं देव्ये नमः नमः सर्वप्रकारवादात्मनवरिष्ठ निवारणं कुरु कुरु फट् श्रियं कुञ्जिका देव्ये ह्रीं ठ स्वाहा शीघ्रमारिष्ट निवारणं कुरु कुरु संहारि क्रीं ठ स्वाहा सारिका भेद महामाया पुण्यमाय कुरु मुक्तिमुनं रक्षां कुरु चामुण्डाय दिव्ये शीघ्रे विघ्ने सर्ववायुकपितं रक्षां कुरु मन्त्रतन्त्र यन्त्र कवचग्रह पीडा नर्तर कृप जन्मदोष नर्तर यस्य जन्मदोष नर्तर मातृदोष नर्तर पितृदोष नर्तर मारण मोहन उच्चारण स्कनुरेण भूत पीत पिचास जात जात समन कुरु सन्धि सरस्वती कण्डिका दिव्ये कलम स्वाकाय विज्मित समन महानंजन शं कुरु स्वाहा सर्वसामग्री भोग सप्त दिवस देहि देहि रक्षां कुरु क्षण क्षण आरिष्ट निवारणं दिवस प्रतिदिवस दुःख हरण मंगलकरणं कार्य सिद्धि कुरु कुरु। हरि ओं श्रीरामचन्द्राय नमः। हरि ओं पूर्वस्य चन्द्रतारकभद्रः पृथिवीदेव्यम् आकाश सर्वारिष्ट निवारणं कुरु कुरु सर्वाहं रक्षां रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्री श्री ॐ ऐं ह्रीं श्री वटुकभैरवाय सर्वविघ्न निवारणं रक्षां कुरु कुरु। ॐ ऐं ह्रीं क्लीं श्री वासुदेवाय नमः वटुकभैरवाय रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्री विष्णु भगवान् नमो प्राज क्षमा कुरु कुरु सर्वविघ्न विनाशाय मम कामपूर्णं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्री श्री वटुकभैरवाय आपदमो सर्व आपदद्रणा सर्वविघ्नयो रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्री दुर्गादेवी रुद्राणी सहिता रुद्रदेवता कालभट्स वटुकभैरव हनुमान समकर ध्वजा आपदो सर्वदोष समाय कुरु कुरु सकल विघ्न विनाश मम शुभ मांगलिक कार्य सिद्धि कुरु कुरु स्वाहा। कृष्णाय वासुदेवाय हरे परमात्मने प्राणकेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरे परमात्मने प्राणकेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरे परमात्मने प्राणकेशनाशाय गोविन्दाय नमो नमः। ॐ नमो भगवते रुद्राय नमः। नमः शिवाय महादेवाय नमस्तुते। सर्वमंगल्ये मंगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमस्तुते। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव सर्विष्टखकाराय नमः। ॐ नमः शिवाय महादेवाय नमस्तुते। ॐ सर्वम ॐ ध्याये नित्यं वयसंनिभं चारचन्द्रावसंसं रत्ने कल्पितं जपसुमृगवारविदहनवदानं पद्मासुखहरं पञ्चवक्त्रनेत्रं नमः शिवाय आसनं नमः। पादासमलाग्नेश्वां धनुषपिते दिलीपजामितार्थं सर्वग्रह सर्वविडासर्वव्याधिकारकं सर्वरिष्टफलदार्थं सर्वमङ्गल्ये मङ्गल्ये शिवे सर्वार्थसाधिके गौरी नारायणी नमस्तुते। ॐ जयन्ति मङ्गला काली भद्रकाली कपालिनी। दुर्गा क्षमा शिवा धात्री स्वाहा नमस्तुते नमस्तुते। ओम गिरिजा च विद्महे शिवप्रिया प्रिया च धीमहि तन्नो दुर्गा प्रचोदयात्। ओम नमः शिवाय महादेवाय नमस्तुते। मंत्रहीनं त्यागीमं भक्तिनार्जनार्थं यत् पूजितं मया देवी परिपूर्णं तदमस्यु। आवाहनं न जानामि विसर्जनं पूजा चैव न जानामि क्षमासि परमेश्वर शरणे मम तस्मै करुणा भवने रक्षं मा परमेश्वर। ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे। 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 तस्य गाक्षलिंगाय नमः। ओम गुजरात समनाथाय नमः। ओम महाराष्ट्र कृष्णेश्वराय नमः। ओम तमिलनाडु रामेश्वराय नमः। ओम गुजरात नागेश्वराय नमः। ओम झारखंड वैद्यनाथाय नमः। ओम महाराष्ट्र त्र्यंबकेश्वराय नमः। ओम उत्तर प्रदेश विश्वनाथाय नमः। ओम महाराष्ट्र भीमशंकरे नमः। ओम उत्तराखंड केदारनाथाय नमः। ओम मध्य प्रदेश ओंकेश्वराय नमः। ओम मध्य प्रदेश महाकालेश्वराय नमः। ओम आंध्र प्रदेश मल्लिकार्जुनाय नमः। तस्य शिव दास ज्योतिर्लिंगाय आसनं नमः पादासंलात्ने स्वाहा। ओम तस्य मा दुर्गा कवचमिदार्थं। मार्कण्डेयोवाच। मार्कंड जी ने कहा, हे पितामह, जो इस संसार में परम गोपनीय तथा मनुष्य के सब प्रकार से रक्षा करने वाले हैं और जो अब तक अपने दूसरे किसी के सामने प्रकट नहीं किया है, ऐसा कोई साधन मुझे बताइए। ब्राह्मण ऐसा साधन तो एक देवी का कवच ही है, जो गोपनीय से परम गोपनीय पवित्र तथा संपूर्ण प्राणियों का उपकार करने वाला है। महामुने, इसे श्रवण करो। प्रथम नाम शैलपुत्री है, दूसरी मृतिका का नाम ब्रह्मचारिणी है, तीसरी स्वरूप चंद्र घंटा के नाम से प्रसिद्ध है, चौथी मूर्ति को कुष्मांड कहते हैं, पांचवी दुर्गा का नाम स्कंद माता है, देवी का छठे रूप को कात्यायनी कहते हैं, सातवें कालरात्रि और आठवीं स्वरूप महागौरी के नाम से प्रसिद्ध है, नवी दुर्गा का नाम सिद्धिदात्री है। ये सब नाम सर्वज्ञ महात्मा वेद भगवान के द्वारा ही प्रतिपादित हुए हैं। जो मनुष्य अग्नि में जल रहा है, रणभूमि में शत्रुओं से घिर गया हो, विषम संकट से फंस गया हो तथा इस प्रकार के भय से आतुर होकर जो भगवती दुर्गा के शरण में प्राप्त हुए हो, उनका कभी कोई अमंगल नहीं होता। युद्ध के समय संकट में पड़ने पर भी उनके ऊपर कोई विपत्ति दिखाई नहीं देती, उनको शोक, दुख और भय की प्राप्ति नहीं होती। जिन्होंने भक्तिपूर्वक देवी का कवच, देवी का स्मरण किया है, उनको निश्चय ही अवधाय होता है। देवेश्वरी, जो तुम्हारी चिंतन करते हैं, उनकी तुम निस्संदेह रक्षा करती हो। चामुंडा देवी प्रेत पर आरूढ़ होती है, बारी भैंस पर सवारी करती है, इंद्री का वाहन ऐरावत हाथी है, वैष्णवी देवी गरुड़ पर ही आसन जमाती है, महेश्वरी वृषभ पर आरूढ़ होती है, कुमारी का वाहन मयूर है। भगवान विष्णु की प्रियतमा लक्ष्मी देवी कमल के आसन पर विराजमान है और हाथों में कमल धारण किए हुए है। वृषभ पर आरूढ़ देवी ने श्वेत रूप धारण कर रखा है, ब्राह्मी देवी हंस पर बैठी हुई है और सब प्रकार के आभूषण से भूषित है। इस प्रकार ये सभी माताएं सब प्रकार की योग शक्तियों से संपूर्ण है। इनके सेवा और भी बहुत सी देवियां हैं जो अनेक प्रकार के आभूषणों की शोभा से युक्त तथा नाना प्रकार के रत्न से सुशोभित हैं। ये संपूर्ण देवियां क्रोध में भरी हुई है और भक्तों की रक्षा के लिए रथ पर बैठी दिखाई देती है। ये शंख, चक्र, गदा, शक्ति और हल, त्रिशूल, खेटक और तमर, हर्षु तथा पाश, पुण्य और त्रिशूल एवं उत्तम सार, धनुष आदि अस्त्र शस्त्र अपने हाथों पर धारण करती है। दैत्यों को शरीर का नाश करना, भक्तों को अभयदान देना और देवताओं का कल्याण करना ही उनके शस्त्र धारण का उद्देश्य है। महान रत्न रूप, अट्टान घोर पराक्रम, महान बल और महान उत्साह वाली देवी, तुम महान भय का नाश करने वाली हो, तुम्हें नमस्कार है। तुम्हारी ओर देखना भी कठिन है। शत्रुओं को भय बढ़ाने वाली जगदम्बिके, मेरी रक्षा करो। पूर्व दिशा में इंद्र अर्थात इंद्र शक्ति, मेरी रक्षा करो। अग्निकण में अग्नि शक्ति, दक्षिण दिशा में वाराही तथा नैऋत्य में खड्गधारिणी मेरी रक्षा करें। पश्चिम दिशा में वारुणी और वायुकण में मृग पर सवार करने वाली देवी मेरी रक्षा करें। उत्तर दिशा में कुमारी और ईशान काल में शूलधारिणी देवी रक्षा करें। ब्राह्मणी, तुम ऊपर की ओर से मेरी रक्षा करो और वैष्णवी देवी नीचे की ओर से मेरी रक्षा करें। इसी प्रकार सबके अपना वाहन बनाने वाले चामुंडा देवी दस दिशाओं से मेरी रक्षा करें। जया आगे की ओर, विजया पीछे की ओर से मेरी रक्षा करें। वाम भाग में अर्चिता और दक्षिण भाग में अपनी रक्षा करें, उद्धतनी शिखा की रक्षा करें और उमा मेरे मस्तक पर विराजमान होकर रक्षा करें, ललाट में मालधारी रक्षा करें और यशस्वी देवी मेरे भोग का संरक्षण करें, भोग के मध्य भाग में त्रिनेत्रा और नथनों की घंटा देवी रक्षा करें, ललाट में मालधारी रक्षा करें और यशस्वी देवी मेरे भोग का संरक्षण करें, भोग के मध्य भाग में त्रिनेत्रा और नथनों की घंटा देवी रक्षा करें, नासिका की सुगंधा और ऊपर के ओठ में चर्चिका देवी रक्षा करें, नीचे की ओठ में अमृत कला तथा जिह्वा में सरस्वती रक्षा करें, हमारी दांतों की ओर चंडिका कंठ प्रदेश की रक्षा करें, चित्रघंटा गले की घाटी की और महामाया तालु में रहकर रक्षा करें, कामी की ठोठी और सर्वमंगला मेरी वाणी की रक्षा करें, भद्रकाली ग्रीवा और धनुर्धरी पृष्ठभयं में रहकर रक्षा करें, कंठ के बारी भाग में नीलग्रीवा और कंठ के नली में नल मेरी रक्षा करें, दोनों कंध में खड़गनी और मेरे दोनों भुजाओं में वज्रधानी रक्षा करें, दोनों हाथ में दंडनी और उंगलियों में अंबिका रक्षा करें, शूलेश्वरी नोखों की रक्षा करें, कुलेश्वरी कुछ पेट में रहकर रक्षा करें, महादेवी दोनों स्तरों की और विनाशिनी देवी मन की रक्षा करें, ललिता देवी हृदय में और शून्य धारिणी उदर में रहकर रक्षा करें, नाभि में कामिनी और विवाह भाग में गृहेश्वरी रक्षा करें, कामिक की और महिषावाहिनी बुधा की रक्षा करें, भगवती कोटि भाग में और विंध्यवासिनी बुद्धों की रक्षा करें, संपूर्ण कामनाओं को देने वाली महाबला देवी दोनों पिंडियों की रक्षा करें, नरसिंहा दोनों घटियों की और तेजस्वी देवी दोनों चरणों के पृष्ठभाग की रक्षा करें, श्रीदेवी पैरों की उंगलियों में और तलवासिनी पैरों में तलुओं में रहकर रक्षा करें, अपनी दाढ़ों के कारण भयंकर दिखाई देने वाले दुष्ट कारिणी देवी नोकों की और ऊर्ध्व केसनी देवी केसों की रक्षा करें, रमाबाइयों के छिद्र में कावेरी और त्वचा के बागेश्वरी देवी रक्षा करें, पार्वती देवी रक्त मर्जा वसा मांस हड्डी और मेद की रक्षा करें, आंतों में कालरात्रि पित्त में और पित्त की मुकुटेश्वरी रक्षा करें, मूलधारा आदि कमल केशों में पद्मावती देवी और कप में चूड़ामणि देवी स्थित होकर रक्षा करें, नख के तेज के ज्वालामुखी रक्षा करें, इसका किसी भी अस्त्र से भेदन नहीं हो सकता वो भेदा देवी शरीर के समस्त संधियों में रहकर रक्षा करें, ब्राह्मणिया मेरी वीर जी की रक्षा करें, क्षेत्रश्री छाया की तथा धर्मधारिणी मेरी अहंकार देवी मेरी धर्मधारिणी देवी मेरी अहंकार मन और बुद्धि की रक्षा करें, हाथ में वज्र धारण करने वाली वज्रहस्ता देवी और प्राण देवी मेरी प्राण अपान व्यान उदान समान वायु की रक्षा करें, कल्याणी से शोभित होने वाली भगवती कल्याणी शोभिनी मेरे प्राण की रक्षा करें, रस रूप गंध शब्द और स्पर्श इन विषयों का अनुभव करते समय योगिनी देवी रक्षा करें तथा सद्गुण रजगुण और तमगुण की रक्षा सदा नारायणी देवी करें, 12 ही आयु की रक्षा करें, वैष्णवी धर्म की रक्षा करें और तथा चक्र चक्र धारण करने वाले देवी यश कीर्ति लक्ष्मी धन तथा विद्या की रक्षा करें, इंद्राणी आप मेरे गोत्र की रक्षा करें, चंडिके तुम मेरे पशुओं की रक्षा करो, महालक्ष्मी पुत्रों की रक्षा करें और भैरवी पत्नी की रक्षा करें, मेरी पद की शुभता तथा मार की छेम करी रक्षा करें, राजा के दरबार में महालक्ष्मी रक्षा करें तथा सब और व्याप्त रहने वाले विजया देवी संपूर्ण भयों से मेरी रक्षा करें। देवी जो स्थान कवच में नहीं कहा गया है, रक्षा से रहित है, वो सब तुम्हारे द्वारा सुरक्षित हो, क्योंकि तुम विजयशालिनी और पापनाशिनी हो। यदि अपने शरीर का भला चाहो तो मनुष्य बिना कवच के कहीं एक पग भी न जाए। कवच का पार करके ही यात्रा करे। कवच के द्वारा सब और से सुरक्षित मनुष्य जहाँ जहाँ भी जाता है वहाँ वहाँ उसे धन लाभ होता है तथा संपूर्ण कामनाओं की सिद्धि करने वाली विजय की प्राप्ति होती है। जो होती है वह जिस जिस अभिष्ट वस्तु का चिंतन करता है उसको निश्चय ही प्राप्त कर लेता है। वो मनुष्य वो पुरुष इस पृथ्वी पर तुलना रही महान ऐश्वर्य का भागी होता है। कवच से सुरक्षित मनुष्य निर्भय हो जाता है, युद्ध में उसकी पराजय नहीं होती तथा वो तीनों लोकों में पूजनीय होता है। देवी का यह कवच देवताओं के लिए भी दुर्लभ है, जो प्रतिदिन न्यायपूर्वक तीन संध्याओं के समय श्रद्धा के साथ इसका पाठ करता है उसे देवी कला प्राप्त होता है तथा वह तीनों लोकों में कहीं भी पराजित नहीं होता। इतना ही नहीं, वह अपमृत रहित हो 100 से भी अधिक वर्ष तक जीवित रहता है। मकरी, चेचक और कर्ण आदि उसकी संपूर्ण व्याधियाँ नष्ट हो जाती हैं। ये नर भांग, अफीम, धतूरे आदि का स्थावर बीज, सांप और बिच्छू आदि के काटने पर चढ़ा हुआ जंगम बीज तथा अहिफेन और तेल के संयोग से आदि से बनने वाला कृत्रिम बीज, ये सभी प्रकार के बीज दूर हो जाते हैं, उनका कोई असर नहीं होता। इस पृथ्वी पर मारण, महन आदि जितने भी अभिचार प्रयोग होते हैं तथा इस प्रकार के मंत्र यंत्र होते हैं, वे सब इस कवच को हृदय में धारण कर लेने पर उस मनुष्य को देखते ही नष्ट हो जाते हैं। यही नहीं, पृथ्वी पर विचरने वाले ग्राम देवता, आकाशचारी देव, विशेष जल के संबंध से प्रकट होने वाले गण और प्रदेश मात्र से सिद्ध होने वाले निम्न कटि के देवता, अपने जन्म के साथ प्रकट होने वाले देवता, कुल देवता, माला, कंठमाला, डांकिनी, शंखिनी आदि अंतरिक्ष में विचरण करने वाले तन बलवती भयानक डांकनियाँ, ग्रह, भूत, पिशाच, यश, गंधर्व, राक्षस, ब्रह्म राक्षस, बेताल, कुष्मांड और भैरव आदि अनिष्टकारक देवता भी हृदय में कवच धारण किए रहने पर उस मनुष्य को देखते ही भाग जाते हैं। कवचधारी पुरुष को राजा से सम्मान वृद्धि प्राप्ति होती है। यह कवच मनुष्य के तेज की बुद्धि करने वाली और उत्तम है। कवच का पाठ करने वाला पुरुष अपनी कीर्ति और विभूषित भूतल पर अपनी श्रेयस के साथ साथ बुद्धि को प्राप्त होता है। जो पहले कवच का पाठ करके उसके बाद सप्तशती चंडी का पाठ करता है, उसकी जब तक वन पर्वत और कानन सहित ये पृथ्वी टिकी रहती है, तब तक यह पुत्र पौत्र आदि संतान परंपरा बनी रहती है। देह का अंत होने पर वह पुरुष भगवती महामाया के प्रसाद से नित्य परम पद को प्राप्त होता है, जो देवताओं के लिए भी दुर्लभ है। ये सुंदर दिव्य रूप धारण करता और कल्याण शिव के साथ आनंद का भागी होता है। इति दिव्य कवच संपूर्णम हिमसाकरणे भंगम निरांजमते भ्रम जदि शुद्धम सुदम्बा मम दोष न विद्यते। चंडी योगम शिव वाच शृणुदेवी प्रयच्छामि पुण्यकास्त्रतौतमं येन मन्त्रप्रभावेण चण्डीजापशुभं भवेत् न कवचं नर्गलास्तोतं कीलकं न रहसकं न सुप्तनाब्धानं च नन्यनां च वाजनं पुण्यकापाठमात्रेण दुर्गापाठफलं लभेत् अतिग्रहतरं देवी देवानापि दुर्लभं गोपनीय प्रयतेन स नीरवि पार्वती मारणं महनं वशं स्तम्भनं चाटनादितं पाठमात्रेण संसीतं पुण्यकास्त्रतौतमम्। अथ मंत्र ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे ओम ग्लौं हुं क्लीं जं शुं ज्वाल ज्वाल जल जल प्रज्जल प्रज्जल ऐं ह्रीं क्लीं चामुण्डाय विच्चे जल हं सं लं छं फट् स्वाहा। नमस्ते चंद्र नमस्ते रुद्ररूपिणी नमस्ते मधुमाधिनी नमः कट्वभारिण्ये नमस्ते महिषामर्दिनी नमस्ते समूहन्त्रैश्चो निशम्भासुरघातिनी जातवन्हि महादेवी जपं सिद्धि पुरुषतमे इंकार सृष्टि रूपाय ह्रींकार प्रतिपालिका क्लिंकारी कामरूपिणी बीजरूपे नमस्तुते बीजरूपे नमस्तुते। चामुण्डे चण्डघातिश्च एकारी वरदायिनी इच्छे चावयते नित्यं नमस्ते मंत्ररूपिणी धां धीं धूं धचटी पत्नी वां वीं बुं वागेश्वरी क्रां क्रीं क्रूं कालिका दिव्ये सां सिं सिं मे शम्भो गुरु हुं हुं हुंकार रूपिणी जं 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 वनादिनी ह्रां ह्रीं ह्रूं भैरवी भद्रे भाविनी तनमे नमः। ॐ कां चं टं तं पां यं सं वीं दुं ऐं वीं हुं छं धिजाग्रं धिजाग्रं त्रोट त्रोट दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णां खां खीं खुं खे चरी तथा सां सिं सुं सप्तसती दिव्य मंत्र सिद्धि कुरुष्य मे। इदं तु पुण्यकास्तोतं मंत्रजागतहितवे अभक्तेन पितात्मं गोपितं रक्ष पार्वती। यस्तु पुण्यकायो देवी हिनं सप्तसती पठे न तस्य जयते सिद्धिरन्ये रोदन यथा। इति श्री रुद्रायणे शिव पार्वती धवसपिते सर्व ग्रह शांति हरिदातम सर्व इष्ट भयकारकं श्री कुंजिका सूक्तं संपूर्णं। भीमेशाग्रणे भंगम निनाञ्जमदे भ्रम यदि शुद्धम सुदम्बा मोधोष न विद्यते। ओम गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात परम ब्रह्म तस्मै श्री गुरुवे नमः। शिव मेरा गुरु है, मैं उनका शिष्य हूँ। शिव मेरा गुरु है, मैं उनका शिष्य हूँ। शिव मेरा गुरु है, मैं उनका शिष्य हूँ। नमो मंगलम भगवान विष्णु मंगलम मंगलम भगवान विष्णु मंगलम गरुड़ाध्वजं मंगलम पुनरीकाक्ष मंगलाय पुनः हरि। ओम वर्धनाय नमः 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 ओम वर्धनाय नमः। ओम ऐं ह्रीं हनुमन्ते श्रीरामदूताय नमः। ओम ऐं ह्रीं हनुमते श्रीरामदूताय नमः। ओम ऐं ह्रीं हनुमते श्रीरामदूताय नमः। ओम ह्रीं श्रीं क्रीं श्री कुबेराय अष्टलक्ष्मी मम गृहे धन पुरय पुरय नमः। ओम ह्रीं काली। मा मनोदुःखहरिण्ये नमः। ओम दक्षिणमुख पंचमुख हनुमते करालवदनाय नमः। ओम ह्रीं ह्रीं सूर्याय नमः। ओम ह्रीं ह्रीं सूर्याय नमः। ओम ह्रीं ह्रीं सूर्याय नमः। ओम नमः हरि मर्कट मर्कटाय स्वाहा। ओम नमः हरि मर्कट मर्कटाय स्वाहा। ओम नमः हरि मर्कट मर्कटाय स्वाहा। ओम क्रीं कालिकाय नमः। ओम क्रीं कालिकाय नमः। ओम क्रीं कालिकाय नमः। ओम नमो भगवते रुद्राय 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 नमः। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्न रुद्र प्रचोदयात्। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्न रुद्र प्रचोदयात्। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्न रुद्र प्रचोदयात्। ओम रुद्राय नमः। तस्य शिवयक्षाणां ओम भोलेनाथाय नमः। ओम काशपतिये नमः। ओम भूतनाथाय नमः। ओम नंदे ओम नंदराजाय नमः। ओम नंदिकेशवाय नमः। ओम ज्योतिर्लिंगाय नमः। ओम महाकालाय नमः। ओम रुद्रनाथाय नमः। ओम भीमशंकरे नमः। ओम नटराजाय नमः। ओम अलंकाराय नमः। ओम चंद्रमौलिये नमः। ओम डमरुधार्ये नमः। ओम चंद्रधार्ये नमः। ओम मल्लिकार्जुने नमः। ओम भीमेश्वरे नमः। ओम विश्वधार्ये नमः। ओम बम भोले नमः। ओम ओंकार श्याम्ये नमः। ओम अंकेश्वराय नमः। ओम शंकर त्रिशूलधार्ये नमः। ओम विश्वनाथाय नमः। ओम गणाधिदेवाय नमः। ओम उमापवते नमः। ओम गणपवते नमः। ओम गणपीताय नमः। ओम भलेबाबाय नमः। ओम शिवाय नमः। ओम शंभुवे नमः। ओम नीलकंठे नमः। ओम महाकालेश्वराय नमः। ओम त्रिपुरारे नमः। ओम त्रिलोकनाथाय नमः। ओम त्रिनेत्रधारे नमः। ओम बर्फनिभावाय नमः। ओम जगत्पीताय नमः। ओम मृत्युंजनाय नमः। ओम नागधारे नमः। ओम रामेश्वराय नमः। ओम लंकेश्वराय नमः। ओम अमरनाथाय नमः। ओम केदारनाथाय नमः। ओम मंगलेश्वराय नमः। ओम अर्धनारीश्वराय नमः। ओम नागार्जुनाय नमः। ओम जटाधारी नमः। ओम गिरीश्वराय नमः। ओम गलसर्पमालाय नमः। ओम दिननाथाय नमः। ओम समनाथाय नमः। ओम जोगिये नमः। ओम भंडारी बाबाय नमः। बम लहरी नमः। ओम गौरीशंकरे नमः। ओम शिवकंदाय नमः। ओम महेश्वराय नमः। ओम महेशे नमः। ओम आलोकनाथाय नमः। ओम आदिनाथाय नमः। ओम देवी देवेश्वराय नमः। ओम प्राणनाथाय ओम शिवम नमः। ओम महादानी नमः। ओम शिवदानी नमः। ओम संकटहारी नमः। ओम महेश्वराय नमः। ओम रूढ़मालधारी नमः। ओम जगपालनकर्ताय नमः। ओम पशुपतये नमः। ओम सोमेश्वरे नमः। ओम दक्षेश्वरे नमः। ओम गृणेश्वरे नमः। ओम मणिमहेश्वरे नमः। ओम अनादे नमः। ओम अमरे नमः। ओम आसुत महाराजाय नमः। ओम बिल्वेश्वरे नमः। ओम दक्षिणेश्वरे नमः। ओम भयंकराय नमः। ओम पातलेश्वराय नमः। ओम भोगेश्वराय नमः। ओम सर्पधारी नमः। ओम त्रिलोकनरसे नमः। ओम हटजीर्गे नमः। ओम विश्लेश्वराय नमः। ओम नागधीराय नमः। ओम सर्वेश्वराय नमः। ओम उमाकंदाय नमः। ओम बाबा चंद्रेश्वरे नमः। ओम त्रिकालदर्शी नमः। ओम त्रिलोकस्वामी नमः। ओम महादेवाय नमः। ओम गौरीशंकरे नमः। ओम उत्तरेश्वरे नमः। ओम नटराह नटेश्वरे नमः। ओम गिरिजापतये नमः। ओम भद्रेश्वराय नमः। ओम त्रिपुनाशके नमः। ओम निजेश्वराय नमः। ओम कृतेश्वराय नमः। ओम जगेश्वराय नमः। ओम अर्पपतये नमः। ओम भिलपतये नमः। ओम जितनाथाय नमः। ओम विश्वेश्वराय नमः। ओम भूतेश्वराय नमः। बेजुनाथाय नमः। ओम नागेश्वराय नमः। तस्य शिव 108 संपूर्णम्। भीमसावृणि भङ्गं निराञ्जपति विष्णुदासन विद्यते तस्य तस्य राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानमे। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानमे। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानमे। तस्य शिव 108 संपूर्णं। भीमस्यावृणिभङ्गमुनिनान्यस्मृतसनविद्यते अल्लादपतितारकुण्डिमन्नदरीजथा पंचकन्नाहरि नित्यं महापापविनाशने ब्रह्मावरारिन्दकारिभानुस्तुतेबुधा गुरुशुक्र शनि राहु केतु कुर्वन् सुप्रभात। ओम नमः भगवते रुद्राय नमः। शिवं करोति कल्याणं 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 शिवं करोति कल्याणं। नमो भगवते रुद्राय नमः। ओम नमः हनुमते रुद्रावताराय सर्वशत्रुसंहरणाय सर्वरोगहराय सर्ववशीकरणाय रामदूताय स्वाहा। ओम नमः हनुमते रुद्रावताराय सर्वशत्रुसंहरणाय सर्वरोगहराय सर्ववशीकरणाय रामदूताय स्वाहा। नमः हनुमते रुद्रावताराय। सर्वशत्रु सर्वरोगहराय सर्ववशीकरणाय रामदूताय स्वाहा। अहिलादपतितारकुन्दिबन्धरी तथा पञ्चकन्ना हरे नित्यं महापापविनाशने ब्रह्मा मुरारी कुन्दकारी भानु देवुध गुरुशुक्र शनि राहु केतु कृपन् शुभ सुप्रभात। ॐ नमो भगवते रुद्राय नमः। अस्तिकस्य मुनिमाधवास्केवनिता जगत्काव्यपतिः शिवमनसा देवी नमः। 33 कोटि देवदेवाय नमः। सर्वदयावहं तस्य ठानाच धमसेपिते सर्वग्रह सर्वभक्त मनस्काम सिद्धं दातुं शुभं भवतु शुभं भवतु शुभं भवतु।